अथ श्री कुञ्जिकास्तोत्रम्। शिव उवाच। ॐ शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्ततम्। येन मन्त्रप्रभावेन चण्डीजाप शुभं भवेत्। न कवचं नार्गलास्तोत्रं किलकं न रहस्यकं, न सूक्तं नापि ध्यानं च न न्यासो न च वाचनम्। कुञ्जिका पाठमात्रेण दुर्गापाठफलं लभेत्। अतिगुह्यतरं देवी देवानामपि दुर्लभम्। गोपनीयं प्रयत्नेन स्वयोनिरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकम्। पाठमात्रेण संसिद्धेत् कुञ्जिकास्तोत्रमुत्ततम्। अथ मन्त्राः। ॐ ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ॐ ग्लौं हुं क्लीं जुं सा ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल। ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ज्वल हं सं लं क्षं फट् स्वाहा इति मन्त्रा। नमस्ते रुद्ररूपिणे नमस्ते मधुमर्दिनि, नमः कैटभहारिण्ये नमस्ते महिषार्दिनि, नमस्ते शुम्भहन्त्रे निशुम्भासुरघातिनि। जागृतं हि महादेवी जपसिद्धं कुरुष्व मे। ऐंकारी सृष्टिरूपाय ह्रीङ्कारी प्रतिपालिका, क्लीङ्कारी कामरूपिण्ये बीजरूपे नमस्तुते। चामुण्डा चण्डघाती च ऐकारी वरदायिनी, विच्चे च भयदा नित्यं नमस्ते मन्त्ररूपिणी। धां धीं धूं दुर्जटे पत्नी, वां वीं हुं वागधीश्वरी, क्रां क्रीं क्रूं कालिका देवी, शां शीं शूं मे शुभं कुरु। हुं हुं हुंकारुरूपिणे जं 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 भनादिनी, भ्रां भ्रीं भ्रूं भैरवी भद्रे भवाने ते नमो नमः। अं कं चं टं तं पं यं शं विं दुं ऐं विं हं क्षं धिजाग्रं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। पां पीं पुं पार्वती पूर्णा, खां खीं खूं खेचरी तथा, सां सीं सूं सप्तशती देव्या मन्त्रसिद्धिं कुरुष्व मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे, अभक्ते नैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनां सप्तशतीं जपेत्, न तस्य जायते सिद्धिरणे रोदनं यथा। इति श्रीहृदयामले गौरीतन्त्रे शिवपार्वती संवादे कुञ्जिकास्तोत्रं सम्पूर्णम्।